नमो नमः। अहं प्राणानन्दरथः। छात्राणाम् अध्ययनं तपः इति विषयोपरि स्वमतं मण्डयितुम् इच्छामि। यथा छात्राणां कृते अध्ययनं तपः भवति, तथैव शिक्षकाणां कृते, गुरुजनानां कृते, परिजनानां कृते, गुरुणां कृते, गुरुकुले भवतु, गृहे भवतु, आश्रमे भवतु, विद्यालये भवतु, विश्वविद्यालये भवतु, यत्र कुत्रापि भवतु, एव तेषां कर्तव्यं वर्तते धर्मस्वरूपम्। छात्राणां मार्गदर्शनं अस्माकं उत्तरदायित्वं वर्तते। तपश्चरणस्य यथा विधयः भवन्ति तथैव अध्ययनस्य अपि विधयः भवन्ति। छात्रः सम्यक्तया तपः करोति वा न, तस्य समीक्षणम् अपि अस्माभिः कर्तव्यम्। पितृहृदयेन मातृहृदयेन अनुकम्पया दयया सहयोगभावेन एव समभावेन शिक्षकाः आचार्याः गुरवः एव छात्राणां लक्ष्यं प्राप्त्यर्थं निरन्तरं चेष्टा करणीया। यथा कृषकः कर्षणाय एव पावर् टिलर्, ट्राक्टर् इत्यादीनां सहायतां नयति, श्रमिकाणां सहायतां स्वीकरोति, उर्वरकस्य एव प्रयोगं करोति, सस्यान् वर्धयति, तथैव एकः छात्रः स्वतपः सम्यक्तया न पारयिष्यति यदि अन्येषां मूलतः शिक्षकाणां शिक्षिकाणाम् अध्यापकानाम् अध्यापिकानां सहायता सः न लभ्यते। अतः निर्मलहृदयेन, त्यागभावनया, विशुद्धभावनया, सेवामनोभावेन एव तेषां ज्ञानवर्धनाय, शङ्कानिवारणाय अस्माकम् अपि उत्तरदायित्वं वर्तते। छात्राणाम् अध्ययनं तपः, गुरूणाम् अध्यापनं मार्गदर्शनं तपः एव। अहं जानामि मार्गे विघ्नाः भवेयुः, यथा आकाशस्थितस्य सूर्यस्य समीपे मेघाः एव आगच्छन्ति। कियत् समयं यावत् वयं सूर्यं द्रष्टुं न शक्नुमः, तथा बाधारूपाः अभ्राः एव दूरं गमिष्यन्ति। यदि दृढसङ्कल्पः छात्रः भवेत्, छात्रस्य दृढसङ्कल्पम् एव वर्धयितुं, कर्मनिष्ठां वर्धयितुम् एव अस्माकम् अपि सहायता आवश्यकी भवति। विश्वासश्रद्धावान् लभते ज्ञानम् इति सत्यं, परन्तु श्रद्धालोः छात्रस्य विश्वासस्य वर्धनाय, शङ्कायाः निवारणाय, दिग्दर्शनाय एव अस्माकं सर्वेषाम् उत्तरदायित्वं वर्तते। नमो नमः। नमो नमः।